स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः ॐ नमस्ते गणपतये त्वमेव केवलं दत्ता त्वमेव केवलं दत्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हत्तासि त्वमेव सर्वं जलविदं ब्रह्मासि त्वं साक्षादात्मादित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवाधातारम् अवानुचानवशिष्यम् अवस्थात्ता आदो अवपुरस्था आदो अवुत्तरात्ता आदो दक्षिणात्ता आदो अवुत्तरात्ता आदो अवचोद्धात्ता आदो अवाध्रात्ता आदो सर्वतो मां पाहि पाहि संसार त्वं जन्मजः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वत्तस्तिष्ठति सर्वं जगदन्त्वयमेश्वरि सर्वं जगदन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा पराणि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं मित्रस्त्वम् अग्निस्त्वं आयुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्माभूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रजितं तारेण ऋद्धम् एतत्तवनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नारस्सन्धानं संहिता सन्धिः सैषा गणेशे विद्या गणकर्षिः चगायत्री छन्दः ॐ श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं त्रिधारिणं प्रदं च वरदं हस्त्रैर्विप्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुरिक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूरन्त्यदृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं च योगी योगिनां वरः ॐ नमो व्रातपदये नमो गणपतये नमः प्रमदपदये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने धूतराय श्रीव्रतमूर्तये नमो नमः एतदुपशीर्ष्यं यो गीते सब्रह्मभूयानि कल्पते सर्वविघ्नैर्नबाध्यते सर्वत्र सुखमेधते सपञ्चमहापापान् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदमधर्वशीर्षमशिष्याय नदेयं यो यदिमोहान् दास्यति सपापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमविचिन्त्यति समाङ्गी भवति चतुर्थ्यामनस्नं जपति विद्यावान् भवति इत्यतर्वणवाक्यं ब्रह्माद्यचरणं विद्यातु नभिर्वेति कदाचनेति यो दूर्वान् पुरैर्यजति सवैश्रुणोपमो भवति यो राजेर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्सायुध्यसमिद्रिर्यजते स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधोपा जित्वा शुद्धमन्त्रो भवति महाविघ्नान् प्रमुच्यते महादोषान् प्रमुच्यते महापापान् प्रमुच्यते ससर्वविद्भवति य एवं वेद इत्युपनिषदो भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिर्यजित्राः स्त्रैरङ्गैः तुष्टुभागं स्वस्तनोभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः अमेवहावास्तो ओश्वरे विश्वारूपाण्याभिधन् सखा सुसेव एजनः यदर्जुनसारमेय ततः पिशङ्गयच्छते वीव भ्राजन्तरिष्टय वस्त्रक्वे एषु वप्सदो ऋषिष्वप स्तेनं राय सारमेय तस्करं वा पुनस्तरा स्तोत्रोनिन्द्रस्य रायसि किमस्मान् दुच्छुनायसे ऋषिष्वप वंशूकरस्य दद्रुहितमदद्दत्तु शूकरः स्तोत्रोनिन्द्रस्य रायसि किमस्मान् दुच्छुनायसे ऋषिष्वप स्वस्तु माता स्वस्तु पिता सस्तु स्वासस्तु विश्वरिः ससन्तु सर्वे ज्ञातय सत्वयमभिरोजनः य आस्ते यश्च चरति यश्च पश्यति नो जनः तेषां संहन्मो
अक्षाणि इडेदं हर्म्यं दधा सहस्रदृङ्गो वृषभो यश्च मुद्रा दुदाचरतु तेन दहस्येन वयं निजनान् स्वापयामसि प्रोष्ठे शजावह्ये शजा नारीर्यास्थल्पशीवरैः स्त्रियो याः पुण्यगन्धास्ताः सर्वाः स्वापयामसि तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् सुब्रह्मण्योऽहं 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 नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षयेभ्यस्तर्पेभ्यो नमः तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् ॐ शं शरवणभवाय नमः ॐ शं शरवणभवाय नमः ॐ शं शरवणभवाय नमः तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् मन्यो विधत्वशिरसा जगदहवोजः पुष्यति विश्वमानुषगो साह्यामरासमार्यन्द्वयायुजातहस्कृतेन सहसा सहस्वरा मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्हो रावणो जातवे एडाः मन्युं विष एडते मानुषीर्याः पाहिनो मन्यो तपसा सुजोषाः अपीहि मन्यो तपसस्तवीयान् तपसा युजाविजयि शत्रून् अमित्रः पुत्रः दस्युः च विश्वासशून्यापरात्पन्नः त्वं हिमन्यो विभूत्योजास्वयम्भूर्भामो भीमादिशाखः विश्वदर्शनिस्सहुरिस्सः आवास्मास्वोजः अभागस्सन्नवपरे एतो अस्मितवक्तृत्वादविश्यस्य प्रदेदः तन्वा मन्यो अक्रतर्जुहीलाहं स्वातनोर्बलदेयायमेहि यन्दे एष्युपमे सर्वान् प्रतीचेन सहुरे विश्वधायः मन्यो वज्रन्नभिमावावपुष्पाहनावृश्यो मृतभोत्यापेः अभिप्रेहि दक्षिणतो ववामेधा पुत्राणि जङ्घना बभूरि जुहोमि ते ध्वरणं मन्त्रो अग्रमुपामुपां सुप्रधामापि बाबा त्वया मन्यो सरधमारुजन्दो हर्षमाणा सोत्कृशिरामत्तः विघ्नेशव आयुधा संसितानाभिप्रयं पुनरो अग्निरूपाः अग्निर्निव मन्यो त्रिशिरसहस्रसेनानिर्नः सहुरे उपजेयेति हत्वा यशत्रून् वेदायस्ववेदो यो विमान्नो मृधो मृदस्व सहस्वमन्यो अभिमातिमस्मै रुजन् वृणन् प्रवृणन् त्रैः शत्रूरो उग्रं देवाजो नन्वारुद्रे रुचीलसन् यसजेकजत्वम् एको बहो नामसि मन्यवेदितो विषं युधये संशिशान्ति अकृत्वया युजावयन्दिवन्तं घोषं विजयाय कुर्महे विजयशकृतृन्द्र इवानो प्रभोस्माकं मन्यो अधिपापवेह प्रियन्ते नाम सफरे गृणीमसि विद्मातं संयुधा बभूथा आभूत्यादहजामद्रसायकदो विवर्षविभूतमुत्तरं कृत्वा नो मन्योदहमेत्येति महागणस्य पुरुहूरदं श्रुति संधृष्टं नरमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः वियन्तधानावर्गेषु तत्र पराजितासो अपनयन्तां जन्मना समरो जिजेम धनुष्यत्रोन्नवगां नृणो जन्मना सर्वाः प्रदिशो जिजेम शान्ताः पृथिवीशिरोन्तरिक्षं नर्मो देव्याभायन्नो अस्तु शिवादिशप्रदिश उद्विषो णागो शान्तु सर्वदशान्तिः आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् दासरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् महादेव्यै विद्महे रामपत्न्यै धीमहि तन्नः सीता प्रचोदयात् दासरथाय विद्महे ऊर्मिळावल्लभाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् नमो भगवते वायुनन्दनाय महाबलाय स्वाहा मन्युराजाय विद्महे रामपुत्राय धीमहि तन्नो मन्युः प्रचोदयात् महाहिमाच्यर्यै विद्महे क्लीन्दामेश्वर्यै च धीमहि तन्नः शक्तिः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णरघुष्वाय धीमहि तन्नो नारसिंहः प्रचोदयात् उग्रं महाविष्णुं गुरुं भगवतो मुन्दुशुभं वेदं मद्रं मृत्युमस्योत्तमाम्यहं ॐ नमो नारायणाय महादेव्यै च विद्महे विष्णुरत्नै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ नमो भगवते वासुदेवाय नमोऽस्तु विष्णुरुचिक्रमे त्रयधानदेवं सवोढवस्य पादं त्रयमोऽस्तु पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् राक्षस्य महादेवस्य धीमहि
तन्नो रुद्रः प्रचोदयात् ॐ सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्मः भवोद्भवाय नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वदर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिपितर्ब्रह्मणोदिपितर्ब्रह्मा शिवो मे अस्तु सदा शिवों सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसारिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् सत्यो तन्नो नन्दिः प्रचोदयात् भद्रं गणे विष्णुया देवाः भद्रं पश्येमाक्षिविजयचित्राः श्रीरङ्गैः सुष्ठुवागुंसुस्तनोभिः व्यशेम देवहिरण्यदायुः स्वस्तिन इन्द्रो वृद्धश्रवाः स्वस्तिनः पूषा स्ववेदाः स्वस्ति नस्तारिक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः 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 शन्नो मित्रस्य वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायोर्त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि अहं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सन्त्वा सन्त्यामि ईशा प्रजामायुद्धनं च ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 आपोष्टामयोः स्थानमुज्येत धातनमहेरणाय रक्षसे योपस्य परमोरसः तस्य भाजयते हनः उशतीरवमातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वरा आपो जनयदाचनः शुद्धोर्गस्नान् समर्पयामि ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः आपोष्टामयो भूस्थानमुज्येत धातन महेरणाय चक्षुषे योगस्य परमोदः तस्य भाजयते हनः श्रीरवमातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वरा आपो जनयदाचनः शुद्धोर्गस्नानं समर्पयामि स्नानानन्तरं पुनः शुद्ध आचमनीयं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थं पुष्पाणि समर्पयामि श्रेष्ठाय नमः अविरार्थं पुष्पाणि समर्पयामि रुद्राय नमः आवरणार्थं पुष्पाणि समर्पयामि कालाय नमः श्रीगन्धान् धारयामि बलविकरणाय नमः धवलाक्षराणि समर्पयामि बलविकरणाय नमः आवरणार्थमलङ्करणार्थम् अक्षरैः पूजयामि पुष्पैः पूजयामि आपोष्टामयो भूस्थानमुज्ये दधातनमहेरणचक्षुषे योगस्थानमुत्सः तस्य भार्येरयनः दुर्गमातरः तस्मात् रङ्गमामवोऽस्य क्षयाय जन्वरा आपो जनयदाचनः शुद्धोर्गस्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थं पुष्पाणि समर्पयामि श्रेष्ठाय नमः अविरार्थं पुष्पाणि समर्पयामि रुद्राय नमः आवरणार्थं पुष्पाणि समर्पयामि कालाय नमः श्रीगन्धान् धारयामि कालाय नमः